बाणकृतं मन्त्रराज शिवैस्तोत्रं ब्रह्मवैवर्तपुराणान्तर्गतं सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगेश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानसक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम् इत्युक्त्वास्तवराजेन नित्यं बाणः सुसंयुतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृत्तिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवं भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचिद्बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमं ब्रह्मवैवर्तपुराणान्तर्गतं सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो
वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारञ्च सुरेशं नीललोहितं योगेश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानशक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम् इत्युक्त्वास्तवराजेन नित्यं बाणः सुसंयुतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरामुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवं भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेक मास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचिद्बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमं ब्रह्मवैवर्तपुराणान्तर्गतं सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा। ॐ नमः शिवाय। बाणासुर उवाच वन्दे सुराणां सारञ्च सुरेशं नीललोहितं योगेश्वरं योगबीजं योगिनां च गुरोर्गुरुं
ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानसक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम् इत्युक्त्वा राजेन नित्यं बाणः सुसंयुतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरामुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवं भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचिद्बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमं ब्रह्मवैवर्तपुराणान्तर्गतं सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा ॐ नमः शिवाय बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगेश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरेण्यं वरदमीड्यं
सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपञ्च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशञ्च भक्तानुग्रहकारकं वेदानसक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम् इत्युक्त्वास्तवराजेन नित्यं बाणः सुसंयुतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरामुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनाद्ध्रुवं भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेक मास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचिद्बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मञ्च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमं ब्रह्मवैवर्तपुराणान्तर्गतं सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा ॐ नमः शिवाय बाणासुर उवाच वन्दे सुराणां सारञ्च सुरेशं नीललोहितं योगेश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च
भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानसक्तायं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसोः परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम् इत्युक्त्वास्तवराजेन नित्यं बाणः सुसंयुतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृत्तिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवं भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचिद्बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमं ब्रह्मवैवर्तपुराणान्तर्गतं सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा ॐ नमः शिवाय बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगेश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं
समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानसक्ता यं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसोह परं व्याघ्रचर्माम्बरधरं वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम् इत्युक्त्वास्तवराजेन नित्यं बाणः सुसंयुतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम् इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम् अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृतिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवं भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं यक्ष्मग्रस्तो वर्षमेक मास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक कदाचिद्बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमं ब्रह्मवैवर्तपुराणान्तर्गतं सौतिरुवाच इदं च कवचं प्रोक्तं स्तोत्रं च शृणु शौनक मन्त्रराजः कल्पतरुर्वसिष्ठो दत्तवान् पुरा ॐ नमः शिवाय बाणासुर उवाच वन्दे सुराणां सारं च सुरेशं नीललोहितं योगेश्वरं योगबीजं योगिनां च गुरोर्गुरुं ज्ञानानन्दं ज्ञानरूपं ज्ञानबीजं सनातनं तपसां फलदातारं दातारं सर्वसम्पदां तपोरूपं तपोबीजं तपोधनधनं वरं वरं वरेण्यं वरदमीड्यं सिद्धगणैर्वरैः कारणं भुक्तिमुक्तीनां नरकार्णवतारणम् आशुतोषं प्रसन्नास्यं करुणामयसागरं हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभं ब्रह्मज्योतिस्वरूपं च भक्तानुग्रहविग्रहं विषयाणां विभेदेन बिभ्रन्तं बहुरूपकं जलरूपमग्निरूपमाकाशरूपमीश्वरं वायुरूपं चन्द्ररूपं सूर्यरूपं महत्प्रभुम् आत्मनः स्वपदं दातुं समर्थमवलीलया भक्तजीवनमीशं च भक्तानुग्रहकारकं वेदानसक्ता यं स्तोतुं किमहं स्तौमि तं प्रभुम् अपरिच्छिन्नमीशान महोवाङ्मनसोह परं व्याघ्रचर्माम्बरधरं
वृषभस्थं दिगम्बरं त्रिशूलपट्टिसधरं संमितं चन्द्रशेखरम् इत्युक्त्वास्तव राजेन नित्यं बाणः सुसंयुतः प्रणमत्शङ्करं भक्त्या दुर्वासाश्च मुनीश्वरः। इदं दत्तं वसिष्ठेन गन्धर्वाय पुरा मुने कथितं च महास्तोत्रं शूलिनः परमाद्भुतम्। इदं स्तोत्रं महापुण्यं पठेद्भक्त्या च यो नरः स्नानस्य सर्वतीर्थानां फलमाप्नोति निश्चितम्। अपुत्रो लभते पुत्रं वर्षमेकं शृणोति यः संयतश्च हविष्यासि प्रणम्य शङ्करं गुरुं। गलत्कुष्ठे महाशूले वर्षमेकं शृणोति यः अवश्यं मुच्यते रोगात् व्यासवाक्यमिति श्रुतं। कारागारेऽपि बद्धो यो नैव प्राप्नोति निर्वृत्तिं स्तोत्रं श्रुत्वा मासमेकं मुच्यते बन्धनात् ध्रुवं। भ्रष्टराज्यो लभेद्राज्यं भक्त्या मासं शृणोति यः मासं श्रुत्वा संयतश्च लभेद्भ्रष्टधनो धनं। यक्ष्मग्रस्तो वर्षमेकमास्तिको यः शृणोति चेत् निश्चितं मुच्यते रोगात् शङ्करस्य प्रसादतः। यः शृणोति सदा भक्त्या स्तवराजमिदं द्विज तस्यासाध्यं त्रिभुवने नास्ति किञ्चिच्च शौनक। कदाचिद्बन्धुविच्छेदो न भवेत् तस्य भारते अचलं परमैश्वर्यं लभते नात्र संशयः। सुसंयतोति भक्त्या च मासमेकं शृणोति यः अभार्यो लभते भार्यां सुविनीतां सतीं रमां। महामूर्खश्च दुर्मेधा मासमेकं शृणोति यः बुद्धिं विद्यां च लभते गुरुपदेशमात्रतः। कर्मदुःखे दरिद्रश्च मासं भक्त्या शृणोति यः ध्रुवं वित्तं भवेत् तस्य शङ्करस्य प्रसादतः। इह लोके सुखं भुक्त्वा कृत्वा कीर्तिं सुदुर्लभां नानाप्रकारधर्मं च यात्यन्ते शङ्करालयं। पार्षदप्रवरो भूत्वा सेवते तत्र शङ्करं शृणोति त्रिसन्ध्यं च नित्यं स्तोत्रमनुत्तमम्। श्रीब्रह्मवैवर्ते महापुराणे ब्रह्मखण्डे शौतिशौनकसंवादे स्तवराज स्तोत्रम संपूर्णम। प्रिय दर्शकों, इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। इसी प्रकार आपसे मिलते हैं अगले वीडियो में। हर हर महादेव।